नमो नमः। भवतां सर्वेषां स्वागतम्। इदानीम् अनुवर्तयामः अस्माकं पठनं बालकाण्डे श्रीमद् वाल्मीकिरामायणे पञ्चत्रिंशः सर्गः। मङ्गलश्लोकेन आरम्भः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहैः। ॐ शान्तिः शान्तिः शान्तिः। ॐ श्री गणेशाय नमः। ॐ श्री सरस्वत्यै नमः। ॐ श्री गुरुभ्यो नमः। रामं रामानुजं सीतां भरतं भरतानुजं सुग्रीवं वायुसूनं च प्रणमामि पुनः पुनः। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने। कौसल्या सुप्रजा रामपूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ नरशार्दूल कर्तव्यं दैवमानिकम्। उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वज उत्तिष्ठ कमलाकान्त त्रैलोक्यं मङ्गलं कुरु। अकर्दममिदं तीर्थं भरद्वाजनिशामय रमणीयं प्रसन्नाम्बु सन्मनुष्यमनो यथा। मानिषादप्रतिष्ठां त्वमगमः शाश्वती समाः यत्क्रौञ्चमिथुनादेकम् अवधीः काममोहितं। न ते वागनृता काव्ये काचिदत्र भविष्यति। कुरु रामकथां पुण्यां श्लोकबद्धां मनोरमां। यावत् स्थास्यन्ति गिरयः सरितश्च महीतले तावद् रामेण कथा लोकेषु प्रचलिष्यति। यावद् रामस्य च कथा त्वत्कृता प्रचलिष्यति तावत् ऊर्ध्वम् अधश्च त्वं मल्लोकेषु निवत्स्यसि। सूर्यस्यापि भवेत् सूर्यो यज्ञैरग्निः प्रभुः प्रभुः। श्रिया श्रीश्च भवेदग्र्या कीर्त्या कीर्ति क्षमा क्षमा। दैवतं दैवतानां च भूतानां भूतसत्तमः तस्य केहि अगुणा देवी वने वाप्यथवा पुरे। गतवर्गे चतुस्त्रिंशः सर्गः पठितवन्तः। कुशनाभस्य पौत्रेष्टिवर्णनं तन्मध्ये ब्रह्मपुत्रस्य कुशस्य कुशनाभं प्रति गाधिनामानं पुत्रम् अवाप्स्यसि इति आशीर्वचनं भवन्तः श्रुतवन्तः। स्वस्य ब्रह्मलोकगमनं च भवति कुशस्य। ततः गादेः उत्पत्तिः अयमेव हि मे पिता इति विश्वामित्रः वदति। विश्वामित्रः मम पिता कुशनाभः न गादिः मम पिता इति वदति। गादेः पिता कुशनाभः। तर्हि गाधिनन्दनः इत्यपि वदन्ति विश्वामित्रं। विश्वामित्रः कः इत्युक्ते तत्र उत्तरं भवति। विश्वामित्र भगिन्याः सत्यवती भगिनी तस्याः अपि वर्णनं भवन्तः श्रुतवन्तः। इदानीम् अग्रे विश्वामित्ररामयोः संवादः। रामस्य गङ्गायाः मूल उत्पत्ति श्रवण इच्छा। ततः विश्वामित्रेण गङ्गायाः उमायाः च उत्पत्ति वर्णनं भवति। तत् तदनन्तरं षड्त्रिंशः सर्गः। तस्मिन् सर्गे विश्वामित्रकृतं शिवपार्वत्योः सुरथवर्णनं। तत् सुरथस्य काल अतीतत्वे देवानां याचनं। तेन संक्रुद्धायाः उमायाः पार्वती क्रुद्धा भवति। संक्रुद्धायाः उमायाः देवानां शापः। धरण्याश्च, धरणी इत्युक्ते भूमिः, अवनिः धरणिः भूमिः। शापः देवानामपि धरण्याश्चापि शापः कथं भवति इति कथायाम् अद्य भवति। ततः देवानां सेनापतिम् अभीप्सितां, सेनापतिम् इच्छतां देवानां
पितामहसमीपे याचनं ते कुर्वन्ति। ततः विस्तरेण कार्तिकेय उत्पत्ति इत्यादि वर्णनं भवति। एवं सर्गत्रयम् एवं भवति। अस्तु, तत्र अनुवर्तयामः। 35 सर्गः। तत्र शोणाकूले, शोणा नदी तीरे, उपास्य रात्रिशेषं तु शोणाकूले महर्षिभिः, निशायां सुप्रभातायां विश्वामित्रो अभ्यभाषत। निशा इत्युक्ते रात्रिः। यदा रात्रिः क्रमशः क्रमशः सुप्रभाता परिणमति, तदा किं भवति, निशायामेव सुप्रभाता भवति किल, क्रमशः। तदा विश्वामित्रः वदति, किं वदति इत्युक्ते रात्रिशेषं यद् अवशिष्टं रात्रि अस्ति तत् सर्वं तत्र उपास्य, इत्युक्ते तत्र निवासं कृत्वा, आवासं कृत्वा, आवासम् इत्युक्ते निवासम्, आवासयन्ति तत्र महर्षयः। महर्षिभिः उपास्य रात्रिशेषं कुत्र, शोणानदी। शब्दम् आगच्छति अत्र। तदानीं विश्वामित्रः अभ्यभाषत। किम् अभिभाषते? सुप्रभाता निशा राम पूर्वा संध्या प्रवर्तते, उत्तिष्ठोत्तिष्ठ भद्रं ते गमनाय अभिरोचय। मङ्गलं भवतु हे राम, उत्तिष्ठ उत्तिष्ठ, गमनाय अभिरोचय। गमनाय इत्युक्ते गमनं प्रति इष्टं प्रसन्नः भूत्वा इदानीं प्रस्थानं वयं कुर्मः इति अर्थः अस्ति। सुप्रभाता, इदानीं मङ्गलसमयः, सन्ध्यासमयः, पूर्वसन्ध्या, प्रातःसन्ध्या इति कृत्वा प्रियवचनं भवति विश्वामित्रस्य सर्वदा रामं प्रति। रामस्य अपि भक्तिः भवति विश्वामित्रं प्रति इति वयं दृष्टवन्तः एषु सर्गेषु। तत् श्रुत्वा वचनं तस्य कृतपूर्वाण्णिकक्रियः, सर्वं तत् पूर्वाण्णिकं, प्रातःकाले यत् यत् कर्तव्यं भवति तत् सर्वं कृतवान् श्रीरामः इति कृतपूर्वाण्णिकक्रियः श्रीरामः। गमनं रोचयति, गमनम् इच्छति, प्रस्थानम् इच्छति, अग्रे कुत्र गन्तव्यम् इति उत्साहः इति सिद्धः अपि। वाक्यं च इदम् उवाच, एतत् वाक्यं वदति श्रीरामः। किं तत् वाक्यम्? अयं शोणः शुभजलः, शोणः, शोणनदी शुभजलः, अगाधः, अगाधः इत्युक्ते किञ्चित् जलं न भवति किल, तत्र अवगाहनं कुर्मश्चेत् अन्तः अन्तः गन्तुं शक्यते इति अगाधः, अत्यन्तं जलं भवति इति अर्थः। अगाधः, पुलिनमण्डितः, सिकता, सिकतम् इति भवति किल, सागरतीरे, बृहत् नदीतीरे सिकता भवति, सिकताभिः अलङ्कृतः भवति। पुलिनमण्डितः इत्युक्ते फैन् सैण्ड् इत्यादिकं भवति किल, तदेव सिकतामण्डितः, पुलिनमण्डितः इत्युक्ते तथा भवति, इत्युक्ते सुन्दरं भवति, तीरमपि। मण्डितः इत्युक्ते अलङ्कृतः इति अर्थः अस्ति। कतरेण पथा ब्रह्मन् सन्तरिष्यामहे वयम्। इदानीम् अगाधः अस्ति, तरितुं कष्टमस्ति किल, नदी तरणम् अति कष्टं भवति, अगाधः अस्ति। किञ्चित् जलमस्ति चेत् सुलभेन तरणं शक्यं, परन्तु तरणमत्र कष्टं दृश्यते इति कृत्वा कतरेण पथा, केन मार्गेण इति। यत्र बहवः मार्गाः सन्ति, ये केन कतरेण मार्गेण इत्युक्ते एतेषु
कः मार्गः इति अर्थः। कतरेण पथा ब्रह्मन् सन्तरिष्यामहे वयम् इति वदति। तदा विश्वामित्रः किं वदति? एवम् उक्तस्तु रामेण विश्वामित्रो अब्रवीत् इदम् एष पन्था मयोद्दिष्टो येन यान्ति महर्षयः इति वदति। इत्युक्ते एवमुक्तः रामेण विश्वामित्रः एवमुक्तः किल पूर्वं। तदा विश्वामित्रः अब्रवीत्। किम् अब्रवीत्? इदम् अब्रवीत्। इदं किम्? एष पन्था मयोद्दिष्टः येन यान्ति महर्षयः। बहु सुन्दरम् अस्ति तत् वाक्यम्। इत्युक्ते एषः मार्गः, पन्था इत्युक्ते मार्गः। केन उद्दिष्टः? मया उद्दिष्टः। इत्युक्ते किं? केचन एव जानन्ति कथं, यत्र मार्गः कष्टः भवति, केन मार्गेण गन्तव्यम् इति केचन एव जानन्ति। तादृश प्रभावशाली विश्वामित्रः। तेन उद्दिष्टः मार्गः एव महामहा ऋषयः अपि ते अपि गच्छन्ति। कथं गच्छन्ति ते? हो, विश्वामित्रः एतत् मार्गं सूचितवान्, अतः वयमपि तेन उत्तमेन मार्गेण गच्छामः इति भवति। अत्र अहं न जानामि आध्यात्मिक अर्थः अस्ति वा इति अहं न जानामि। किमर्थम् इत्युक्ते यत्र यत्र उत्तमोत्तमगतिं वयं प्राप्तुम् इच्छामः, तत्र अस्माकम् अन्तरङ्गे अपि एकं ऋषिभावः भवति। इत्युक्ते विश्वामित्रः अस्माकम् अन्तरङ्गे अपि भवति। सः एव अस्मान् नयति कदाचित् उत्तमगतिम्, उत्तममार्गं। तदपि आध्यात्मिक अर्थः अपि अत्र भवेत्, परन्तु अहं न सम्यक् सर्वं न जानामि। परन्तु मया उद्दिष्टः ते सर्वे अपि तथैव गत्वा दूरम् अध्वानं गते अर्धदिवसे तदा। तर्हि पुनः एकवारं वयं सर्वे वदामः। एष पन्था मयोद्दिष्टः येन यान्ति महर्षयः इति वदामः। अनन्तरं ते गत्वा दूरम् अध्वानम् इत्युक्ते मार्गम्, अध्वा इत्युक्ते मार्गं, दूरम् अर्धदिवसे, गते अर्धदिवसे, अत्र शब्दम् आगच्छति। ते गत्वा दूरम् अध्वानं गते अर्धदिवसे। अर्धदिवसे गते, यदा ते अर्धदिनं यावत् दूरं गच्छन्ति मार्गं, जाह्नवीं सरितां श्रेष्ठां, नदीनां श्रेष्ठां, नदीनां वरां, नदीनाम् उत्तमां जाह्नवी नदीं ददृशुः। ते पश्यन्ति। मुनिसेविताम् इत्युक्ते उत्तमोत्तमजनाः एव जाह्नवीं भजन्ते। इत्युक्ते तत्र स्नानं कुर्वन्ति, पूजां कुर्वन्ति, उत्तमोत्तमजनाः एव तत्र आगच्छन्ति, सेवन्ते इति अस्ति। सौन्दर्यमपि अत्र। तां दृष्ट्वा इत्युक्ते तां सरितां श्रेष्ठां दृष्ट्वा पुण्यसलिलां, सलिलम् इत्युक्ते जलं, पुण्यजलयुक्ता नदी, हंस सारस पक्षी सेवितां, पक्षिणाम् अपि सेवा भजन्ते। ते अपि सौन्दर्यं दृष्ट्वा पक्षिणः अपि तत्र आगच्छन्ति स्नानं कर्तुम् इति अस्ति। बभूवुः मुनयः सर्वे तथा पूजां कृत्वा सेवां कृत्वा मुनयः सर्वे अपि मुदिताः सन्तुष्टाः भवन्ति। बभूवुः इत्युक्ते भवन्ति स्म। ते सर्वे मुनयः सह राघवाः इत्युक्ते रामलक्ष्मणाभ्यां सहिताः मुनयः सर्वे अपि तत्र आगत्य स्नानं कृत्वा पूजां कृत्वा सेवां कृत्वा सन्तुष्टाः भवन्ति। तस्याः तीरे तदा इत्युक्ते जाह्नव्याः नद्याः तीरे तदा सर्वे चक्रुः आवासपरिग्रहम्। आवासयन्ति सर्वे, नाम तत्र निवासमपि तत्रैव कथं निवासम् इत्यादिकं कुर्वन्ति।
तत् कार्यं यथा निवास सुखं तत्र ते वस्तुं शक्यते तथा ते कुर्वन्ति, चक्रुः इत्युक्ते कुर्वन्ति स्म। ततः स्नात्वा यथा न्यायं सन्तर्प्य पितृदेवताः, नद्याः स्नानानन्तरं सामान्यतया पितृदेव सन्तर्पणं ते कुर्वन्ति। हुत्वा चैव अग्निहोत्राणि, तथैव यत् कार्यं भवति अग्निहोत्रम् इत्यादि कार्यं तत् तत्र हवनम् इत्यादिकं कृत्वा प्राश्य इत्युक्ते भोजनम् इत्यादिकं कृत्वा तदनन्तरं अमृतवत् हविः इत्युक्ते हुताशनः अपि, अग्निदेवः अपि भोजनं खादति किल, तत् यज्ञसमये यत् भक्त्या वयं प्रदास्यामः अग्नये तत्सर्वम् अग्निः अपि भुञ्जते प्राश्य। ते अपि सर्वे तथा कृत्वा सर्वं विविशुः जाह्नवीतीरे शुभा मुदितमानसाः प्रविशन्ति, जाह्नवीतीरे गच्छन्ति, तीरं गच्छन्ति। शुभाः सर्वे अपि शुभाः मङ्गलयुक्ताः शुचि भूत्वा सर्वे इति अर्थः। इत्युक्ते ते न केवलं शारीरकशौचं मानसिकशौचम् अपि अत्यन्तं भवति एतेषाम्। अतः मुदितमनसाः, अत एव सन्तुष्टमनसाः भवन्ति एते सर्वे। विश्वामित्रं महात्मानं परिवार्य समन्ततः, सर्वे अपि विश्वामित्रस्य परितः, हालिवुड् स्टार् आगच्छति चेत् तथैव सर्वे तस्य परितः गच्छन्ति किल, तथैव विश्वामित्रमपि ज्ञानवान्, शुभकथाः कथाः अपि वदति, पुनः तस्य वचनमपि अतीव रोचते, इत्युक्ते विश्वतोमुखं भवति सर्वं, ज्ञानसम्पन्नयुक्तं भवति वचनं तस्य। अतः परिवार्य समन्ततः विष्टिताः च यथा न्यायं राघवौ च यथा रथः, तत्र समीपे तिष्ठन्ति, उपविशन्ति इत्यादिकं। सम्प्रहृष्टमनाः, प्रहृष्टः इत्युक्ते सन्तुष्टाः, आनन्दयुक्ताः, सम्पृष्टमनाः रामः विश्वामित्रम् अथ अब्रवीत्। किम् अब्रवीत् रामः विश्वामित्रं? सुन्दरनद्याः जाह्नव्याः तीरे स्थित्वा किं वदति रामः? भगवन् श्रोतुमिच्छामि गंगां त्रिपथगां नदीं। गंगा इति त्रिपथगा इति प्रसिद्धि अस्ति, नामद्वयम्, अनेके नाम, अनेकानि नामानि सन्ति। इत्युक्ते गंगा, जाह्नवी, भागीरथी इत्यादि। त्रैलोक्यं कथम् आक्रम्य गता सा गंगा? त्रैलोक्यं कथम् आक्रम्य, सर्वं त्रैलोक्यमपि कथम् आक्रम्य गता सा? कथं गता त्रैलोक्यं? नदनदीपतिं कथं गता त्रैलोक्यम् आक्रम्य? प्रथमं त्रैलोक्यम् आक्रम्य नदनदीपतिः इत्युक्ते कः? समुद्रः। समुद्रं प्रति इत्युक्ते नदनदीपतिम्, अन्ते गंगा समुद्रं प्रविशति किल, तथा त्रैलोक्यम् आक्रम्य, व्याप्य, आक्रम्य इत्युक्ते व्याप्य, त्रैलोक्यमपि कथं व्याप्य सागरं प्रति गच्छति इति आश्चर्यं किल। त्रिपथगा इत्युक्ते त्रैलोक्यं, कथमेतत् इति पृच्छति। प्रश्नः स्पष्टः किल भवतां सर्वेषां? भगवन् श्रोतुमिच्छामि गंगां त्रिपथगां नदीं, त्रैलोक्यं कथम् आक्रम्य गता नदनदीपतिम्। एवं चोदितः रामवाक्येन विश्वामित्रः महामुनिः वृद्धिं जन्म च गंगायाः वक्तुम् एव उपचक्रमे। एवं पृच्छति
रामः पृच्छति, तेन उत्साहं प्राप्नोति। तथा एव रामवाक्येन चोदितः इत्युक्ते रामवाक्येन उत्साहं प्राप्य सः विश्वामित्रः महामुनिः किं वदति, वृद्धिं जन्म, गङ्गायाः जन्म अपि वदति, वर्धनमपि वदति, कथं गङ्गायाः व्याप्यं, त्रैलोक्यव्याप्यं कथम् इत्यादिकं वक्तुमेव उपक्रमति। उपचक्रमे इत्युक्ते उपक्राम्यति, उपक्रमति इति अर्थः। शैलेन्द्रः हिमवान् राम, धातूनाम् आकरः महान्। धातूनाम् आकरः इत्युक्ते पर्वतः धातूनां निधिः भवति। इत्युक्ते तत्र आयः, सुवर्ण, रजतम् इत्यादिकं धातूनां विविधधातवः भवन्ति किल। अस्माकं पात्राणि, अस्माकं पाकशाला समये पात्राणि भवन्ति, पात्रनिर्माणं कथं भवन्ति, आयसनिर्माणं, पात्र, चमसः, स्थालिका इत्यादिकं धातूनामेव निर्माणं भवति, वस्तूनि सर्वाणि। तेषां धातूनां निधिः कुत्र भवति इत्युक्ते पर्वतः एव भवति निधिः। अतः पर्वतः इत्युक्ते धातूनाम् आकरः इति वदन्ति। धातूनाम् आकरः इत्युक्ते पर्वतः। शैलानाम् इन्द्रः इत्युक्ते पर्वतानां श्रेष्ठः। कः पर्वतानां श्रेष्ठः? हिमवान् इति वाक्यस्य अर्थः। हे राम संबोधन, शैलेन्द्रः हिमवान्, धातूनाम् आकरः महान्। महान् धातूनाम् आकरः, सामान्यपरिमाणमपि न, महापरिमाणम् इति। तस्य हिमवतः, तस्य इत्युक्ते कस्य? शैलेन्द्रस्य, हिमवतस्य इति। हिमवान् हिमवतः शैलेन्द्रस्य इति अर्थः। तस्य कन्याद्वयं हे राम रूपेण असामान्यम् अप्रतिमं भुवि, इत्युक्ते अवनि, अवनौ, अवनिः इत्युक्ते भूमि, अवनौ भूमौ रूपेण समानमस्ति वा? अन्या स्त्री तथा रूपेण समानमस्ति वा इत्युक्ते न। अत्यन्तं सुन्दर रूपयुक्ता कन्याद्वयम् इति कस्य? शैलेन्द्रस्य। पृष्टमस्ति भवतां सर्वेषाम्? इदानीं वदन्तु, कन्याद्वयं कस्य? शैलेन्द्रस्य। सर्वे वदन्तु, हिमवतः शैलेन्द्रस्य इति वदन्तु। हिमवतः। इदानीं हिमवतः प्रिया पत्नी का इति प्रश्नः अस्ति अग्रे। सा एव या मेरुदुहिता कयोः माता? कन्याद्वयोः माता किल। तयोः कन्याद्वयम् अस्ति, कस्य? हिमवतः कन्याद्वयं। या मेरुदुहिता एव तयोः माता सुमध्यमा इत्युक्ते सुन्दर स्त्री इति अर्थः। सुमध्यमा नाम्ना, मेरुदुहिता नाम्ना मेना मनोज्ञा इति नाम। सा एव हिमवतः प्रिया पत्नी इति अस्ति कथा। तस्यां गंगा इयम् अभवत् ज्येष्ठा, हिमवतः सुता इत्युक्ते ज्येष्ठा सुता इत्युक्ते ज्येष्ठा पुत्री हिमवतः का इति प्रश्नः। तत्र उत्तरं किमस्ति? गंगा इयं, गंगा इति अस्ति। गंगा इयम् अभवत् ज्येष्ठा। अभवत् जननं प्राप्तवती गंगा, कस्यां? तस्याम् इत्युक्ते या मेरुदुहिता हिमवतः प्रिया पत्नी सा अस्ति, तस्यां गंगा हिमवतः सुता ज्येष्ठा। स्पष्टं किल? इदानीम् उमा नाम द्वितीया अभूत् कन्या, तस्य एव राघव। तस्य एव इत्युक्ते कस्य? शैलेन्द्रस्य, हिमवतः। द्वितीया कन्या इत्युक्ते द्वितीया पुत्री, द्वितीया सुता नाम्ना उमा, तस्य एव राघव अभूत्। अभूत् इत्युक्ते जननं,
अभवत् इति अर्थः। अथ भवन्तः जानन्ति किल, सो तदनन्तरं किम् अभवत्, अथ ज्येष्ठाम् इत्युक्ते गङ्गां, सुराः इत्युक्ते देवाः सर्वे देवकार्यम् इच्छता, देवकार्यचिकीर्षया, चिकीर्षा इत्युक्ते कर्तुम् इच्छा, देवकार्यं कर्तुम् इच्छा, चिकीर्षया शैलेन्द्रं वरयन्ति सर्वे अपि। किं वरयन्ति, वरयामासुः गंगां, गंगां वरयन्ति। कृपया गंगां प्रददातु अस्माकं कृते इति। त्रिपथगां नदीम् इति। देवाः सर्वे अपि तादृश प्रभावशाली सा गंगा उत्तमोत्तमा इति अर्थः अस्ति। शैलेन्द्रं वरयामासुः गंगां, त्रिपथगां नदीम् इत्युक्ते प्रार्थयन्ति इति अर्थः शैलेन्द्रं। तदानीं शैलेन्द्र हिमवान् किं करोति, ददाति पुत्रीं। किमर्थं ददाति, लोकपावनी, लोककल्याणार्थम् इति मत्वा धर्मेण हिमवान् तनयां ददाति, ददौ इत्युक्ते ददाति। लोकपावनीं, लोकमेव पावनं कारयति गंगा इति कारणात् ददाति। सा गंगा स्वच्छन्दपथगा इत्युक्ते यत् मार्गं गन्तुम् इच्छति गंगा स्वच्छन्देन इत्युक्ते स्वेन इच्छया, स्वया इच्छया इति अस्ति अर्थः। स्व इच्छा भवति। स्वच्छन्दः इत्युक्ते स्वस्य स्वातन्त्र्यम् इति अर्थः। स्वस्य स्वातन्त्र्येण इत्युक्ते कस्यापि शक्तिः न भवति एवं गच्छतु इति वक्तुं, तथा प्रभावशाली सा गंगा इति अर्थः अस्ति। स्वच्छन्दपथगां, मार्ग, पथ इत्युक्ते मार्ग, मार्गेण गच्छति, स्वस्वातन्त्र्यमार्गेण गच्छति गंगा इति अर्थः। इति तादृश शक्तिमती सा इति अपि अर्थः अस्ति। स्वच्छन्दपथगां गंगा त्रैलोक्यहितकाम्यया तां गंगां ददाति हिमवान् तनयां लोकपावनीं स्वच्छन्दपथगां गंगां त्रैलोक्यहितकाम्यया ददाति इति अस्ति। एवं कथा अस्ति। प्रतिगृह्य त्रिलोकार्थं त्रिलोकहितकाङ्क्षिणः, त्रैलोक्यमपि हितं ते चिन्तयन्ति। गंगा सहितः देवाः इदानीं हितकाङ्क्षिणः प्रतिगृह्य इत्युक्ते स्वीकृत्य गंगाम् आदाय ते अगच्छन्, गंगां स्वीकृत्य ते अगच्छन् इति। कृतार्थेन अंतरात्मना, कृतार्थेन अंतरात्मना इत्युक्ते यदा अंतरात्मा कथं सुखं भवति, यदा वयं किमपि कार्यं कर्तुम् इच्छामः तदा अर्धं कार्यं भवति चेत् अंतरात्मना सुखं न भवति किल। कार्यं समाप्तं भवति चेत् एव अर्थं, यदर्थं कार्यम् आरभते तदर्थं सम्पूर्णं भवति चेत् कृतार्थः इति। तेन कृतार्थेन अंतरात्मना, अंतरात्मा अपि इदानीं सन्तुष्टः अस्मि इति भवन्ति किल, अस्माकमपि भावः भवति किल। तदेव अत्र कृतार्थेन अंतरात्मना इति भावप्रकटनमस्ति अत्र। एतत् सामान्यजीवनसमये अपि वयम् एतादृश भावप्रकटनं वक्तुं शक्नुमः। अतः एव रामायणस्य कथा श्रवणमस्ति। इत्युक्ते जीवने अपि एतादृश मध्ये भावं यदस्ति तत् पुनः वयं सम्भाषणे अपि वक्तुं शक्नुमः। या च अन्या शैलदुहिता इत्युक्ते या शैलपुत्री कन्या अन्या आसीत्, द्वितीयपुत्री सा कन्या आसीत् रघुनन्दना, शैलदुहिता उग्रं सुव्रतम् आस्ताय तपः तेपे तपोधना। उग्रं तपः, तपति पार्वती देवी। सुव्रतं, सुव्रतं सुष्ठुव्रतं
उग्रं तपः तप्यति तपोधना। उग्रेण तपसा सा तपोधना तपति इति अर्थः। उग्रेण तपसा युक्तां ददौ शैलवरः सुतां रुद्राय इत्युक्ते शङ्कराय शिवाय ददाति। उग्रेण तपसा युक्तां तां तां पार्वतीम् उग्रेण तपसा युक्तां पार्वतीं ददाति। शैलवरः इत्युक्ते हिमवान् शैलेन्द्रः इति अर्थः। सुतां कस्मै ददाति इत्युक्ते विवाहम् इत्यादिकं। रुद्राय प्रतिरूपाय इत्युक्ते उत्तमोत्तमरूपाय सदृशम् उमां लोकनमस्कृताम् इत्युक्ते लोक देवानामपि सर्वेषामपि लोकानामपि सर्वेषामपि नमस्कृताम् उमां पूजिताम् उमाम् इत्युक्ते पूज्या सा इति अर्थः। पूज्यभावेन लोकाः अपि सम्मानं कुर्वन्ति इति उमां लोकनमस्कृताम्। एते द्वे पुत्र्यौ किल सुते एते ते सुते शैलराजस्य लोकनमस्कृते गंगा अपि लोकनमस्कृते पार्वती अपि लोकनमस्कृता इति अर्थः। गंगा अपि लोकनमस्कृता। एते द्वे ते सुते लोकनमस्कृते गंगा च सरितां श्रेष्ठा उमा देवी च राघवा इति कथा। द्वे के ते सुते इत्युक्ते गंगा च उमादेवी च इति उत्तरमस्ति। गंगा का सरितां श्रेष्ठा, उमादेवी का इत्युक्ते उग्र तपो युक्ता। शिव आराधनमपि उमादेवी करोति इति एवं कथा अस्ति एतावत् पर्यन्तम्। एतत्ते सर्वमाख्यातं तथा त्रिपथगामिनी खं गता प्रथमं तात गतिमतां वरा सुरलोकं समारूढ़ा विपापा जलवाहिनी इत्युक्ते कथं त्रिपथगामिनी भवति गंगा इत्युक्ते प्रथमं स्वर्गलोकं गच्छति इति अर्थः अस्ति। इत्युक्ते इदानीं कथं त्रिपथगा इति आरम्भं कथायाः सर्वं तत् वदति, कथम् अभवत् एतत् सर्वम् इति वदति। गतिमतां वर इत्युक्ते रामस्य सुन्दरवर्णनं। गमनसमये अत्यन्तं श्रेष्ठं ये गच्छन्ति जनाः तेषामपि अत्यन्तं सौन्दर्यं भवति। राम यदा यदा गच्छति गमनं करोति चलनं करोति द्रष्टुमपि अत्यन्तं सौन्दर्यं वर्तते रामे इति गतिमतां वर हे राम इति रामस्य प्रशंसा अस्ति अत्र। इदानीं गङ्गायाः अपि गतिं वदति इत्युक्ते गङ्गायाः अपि गमनं। प्रथमं गमनं कुत्र अस्ति? खम् आकाशमेव प्रथमं गमनं। कं गता प्रथमं सा एव गंगा त्रिपथगामिनी इति कथा। सुरलोकं समारूढ़ा तत्र समारूढ़ा इत्युक्ते तत्र आरोहणं। समारूढ़ा इत्युक्ते आरोहणं देवलोकं स्वर्गलोकं प्रति आरोहणं तथा करोति। विपापा इत्युक्ते पापरहिता पावनी किल। पावनी इत्युक्ते जलवाहिनी इति सा गंगा जलवाहिनी इति। इदानीं 36 सर्गः। वाक्यं वदति किल विश्वामित्रः, तत् वाक्यं वदति किल। उक्तवाक्ये यदा वाक्यं वदति विश्वामित्रः एतत् मुनौ मुनौ इत्युक्ते विश्वामित्रे सति सप्तमी उक्तवाक्ये इदानीं विश्वामित्रः एव उक्तवाक्यः इत्युक्ते तेन वाक्यम् उक्तं किल।
अतः सः उक्तवाक्यः मुनिः इत्युक्ते यदा तत् वाक्यं वदति तदा इति अर्थः। उक्तवाक्ये विश्वामित्रे तस्मिन् विश्वामित्रे उभौ रामलक्ष्मणौ राघवलक्ष्मणौ प्रतिनन्द्य इत्युक्ते प्रतिनन्द्य कथां बहु उत्तमम् उक्तवान् भवान् इति प्रशंसां कृत्वा इति प्रतिनन्द्य कथां कथामपि प्रतिनन्द्य कथा अपि सम्यक् अस्ति इति ते सम्भाव्य वीरौ कौ वीरौ रामलक्ष्मणौ ऊचतुः वचनं वदतः। मुनिपुङ्गवं मुनिश्रेष्ठं वचनं वदतः स्म। किं तत्? हा, धर्मयुक्तम् इदं ब्रह्मन् कथितं परमं त्वया इति वदति। बहु धर्मयुक्तं कथितं परमं धर्मयुक्तं कथितं ब्रह्मन् त्वया इति वदति। भवता सम्यक् उक्तं, धर्मयुक्तमपि उक्तम् इत्युक्ते तत्र किञ्चित् धर्मयुक्तरहस्यं भवति इति कथासु इति अर्थः अस्ति। तदर्थं परमं एतत् अस्ति इति वदति। दुहितुः शैलराजस्य ज्येष्ठायाः इत्युक्ते शैलेन्द्रस्य ज्येष्ठायाः इत्युक्ते गङ्गायाः शैलेन्द्रस्य पुत्र्याः दुहितुः इत्युक्ते पुत्र्याः वक्तुमर्हसि इतोपि वदतु इति ते वदन्ति। इतोपि वदतु इति वदन्ति। विस्तरं वदतु इति। विस्तरज्ञः असि भवान् विस्तरज्ञः, विस्तारं ज्ञानं सम्पूर्णज्ञानमस्ति भवतः इति विस्तरं वदतु। विस्तरज्ञः दिव्यमानुषसम्भवम्। एतत् सामान्यसम्भवं नास्ति। एतत् दिव्यसम्भवमपि मानुषसम्भवमपि दिव्यमानुषसम्भवम् एतत् कृपया विस्तरं वदतु। पुनः अत्र पुनः एकः प्रश्नः अस्ति। केन हेतुना इति प्रश्नः अस्ति रामलक्ष्मणयोः। त्रीन् पथः इत्युक्ते मार्गत्रयं। त्रीन् पथः केन हेतुना प्लावयेत् लोकपावनी। इदानीं केन कारणेन, केन हेतुना इत्युक्ते किम् अत्र कारणम् अस्ति? त्रीन् पथः इत्युक्ते केन हेतुना प्लावयेत् इत्युक्ते तथा श्रवणं प्रश्रवणं तथा गमनम् इति अर्थः अस्ति। प्लावयेत् प्लवनं तथा प्लावयेत् लोकपावनी इति अर्थः। कथं गंगा त्रिपथगा विश्रुता सरिदुत्तमा। सरिदुत्तमा इत्युक्ते नदीनां श्रेष्ठा, सरितां श्रेष्ठा सरिदुत्तमा। विश्रुता इत्युक्ते प्रसिद्धा। कथं प्रसिद्धा गंगा इति प्रश्नः। अत्र पश्यन्तु, प्रथमप्रश्नः अस्ति केन कारणेन प्लावयति। त्रीन् मार्गान् केन कारणेन प्लावयति इति प्रथमप्रश्नः। कथं प्रसिद्धा भवति, त्रिपथगा इति प्रसिद्धा कथं भवति इति द्वितीयप्रश्नः। त्रिषु लोकेषु कैः कर्मभिः समन्विता इति प्रश्नः। इत्युक्ते प्रसिद्धा गंगा प्रसिद्धा भवति चेत्, प्रसिद्धा इत्युक्ते कैः कर्मभिः, केन कर्मणा प्रसिद्धा इति भवति किल। कैः कर्मभिः प्रसिद्धा भवति, त्रिषु लोकेषु समन्विता भवति इत्युक्ते आश्चर्यं किल एतत् इति तथा रामलक्ष्मणौ पृच्छतः स्म। तथा ब्रुवति काकुत्स्थे। रामः यदा वदति, काकुत्स्थ इति राम,
तथा ब्रुवति काकुत्स्थे विश्वामित्रः तपोधनः। विश्वामित्रः तपो तपः एव धनमस्ति किल विश्वामित्रस्य, अतः एव सः तपोधनः विश्वामित्रः। निखिलेन कथां सर्वां ऋषिमध्ये न्यवेदयत्। इत्युक्ते कथां सर्वमपि वक्तुम् इच्छति। वक्तुं सर्वं वक्तुम् इच्छति। निखिलेन इत्युक्ते आदितः आरभ्य अन्तपर्यन्तं निखिलेन सर्वं ऋषिमध्ये न्यवेदयत्। कथां निवेदयति स्म। कथम् अत्र वदति पश्यतु अग्रे। पुरा राम, पूर्वं, पुरा इत्युक्ते पूर्वं, राम कृतोद्वाहः शितिकण्ठः महातपाः। कृतोद्वाहः इत्युक्ते विवाहं समाप्तं विवाहः अभवत्। कस्य? शङ्करस्य, शिवस्य। शितिकण्ठः इत्युक्ते भगवान् शङ्करस्य विवाहानन्तरं, कृतोद्वाहः इत्युक्ते विवाहानन्तरं सः महातपाः किल शङ्करः शिवः। शितिकण्ठः दृष्ट्वा च भगवान् देवीं दृष्ट्वा इत्युक्ते पार्वतीं दृष्ट्वा मैथुनाय उपक्रमति। मैथुनाय उपक्रमते। रतः पति पत्नी यत् रतः भवति तत्, तस्य संक्रीडमानस्य महादेवस्य धीमतः, धीमान् अस्ति सः महादेवः, एवं क्रीडमानस्य पार्वत्या सह शितिकण्ठस्य देवस्य दिव्यं वर्षशतं गतम्। इत्युक्ते बहुकालं तथा गतम् इति अस्ति। न च अपि तनयः राम तस्याम् आसीत् परन्तप। न तनयः पुत्रः तस्याम् आसीत् तदानीम् इति अर्थः। हे परन्तप, हे राम, तदानीं किम् अभवत्? सर्वे देवाः समुद्युक्ताः, ते सिद्धाः भवन्ति। पितामह पुरोगमाः, पितामह तत्र पितामह समीपे ते गच्छन्ति। यत् इह उत्पद्यते भूतम्। इदानीं यत् वा पुत्रजननं वा किमपि अत्र प्राप्यते चेत् यदि यत् इह उत्पद्यते भूतं, कः तत् प्रतिसहिष्यति इति प्रश्नः भवति तेषां। यदि अत्र पुत्रजननं भवति तर्हि लोकः सहिष्यति वा, धारयितुं शक्नोति वा लोकः इति तेषां प्रश्नः भवति। अभिगम्य सुराः, देवाः सर्वे अभिगम्य प्रणिपत्य इदम् अब्रुवन्। प्रणामं कृत्वा सुराः सर्वे, हे देव महादेव, ते तत्र गच्छन्ति। अभिगम्य इत्युक्ते महादेवस्य पार्श्वे गच्छन्ति। तत् सम्यक् नास्ति किल। पार्वती क्रुद्धा भवति किल। अस्मिन् समये किमर्थम् आगच्छन्ति इति क्रुद्धा भवति किल पार्वती देवी। परन्तु तथा ते देवाः तत् किञ्चित् सम्यक् न कृतं। देवैः तत् सम्यक् न कृतं। तत् अभिगम्य सुराः सर्वे प्रणिपत्य इदम् अब्रुवन्। हे देव महादेव, हे शंकर शंभो, लोकस्य अस्य हिते रता। अस्य लोकस्य हितमेव चिन्तयति किल भवान् इति तं वदन्ति। सुराणां प्रणिपातेन, देवानां प्रणामेन भवान् प्रसादं कर्तुम् अर्हसि इति वदन्ति। न लोकाः धारयिष्यन्ति तव तेजः सुरोत्तमा। तव तेजः लोकाः अपि धारयिष्यन्ति वा इत्युक्ते न धारयिष्यन्ति।
हे सुरोत्तमा, हे सुराणां श्रेष्ठः, हे भगवान् शङ्कर इति। भगवान् शङ्कर ब्राह्मेण तपसा युक्तः देव्या सह तपश्चरः। इदानीं किं वदन्ति? कीदृशेन तपसा ब्राह्मेण तपसा युक्तः भवान् देव्या सह तपं करोतु, तपः तपः करोतु इति वदन्ति। इत्युक्ते एवं पुत्रजनने कार्यं मास्तु इति अर्थः अस्ति। तत् सम्यक्, तदर्थमेव पार्वती अत्यन्तं क्रुद्धा भवति अग्रे। एवं वदन्ति ते त्रैलोक्यहितकामार्थं ते किं वदन्ति देवाः? त्रैलोक्यमपि हितकामार्थं तेजः, यदि तेजः उद्भवति रतेन, शिवपार्वत्योः रतेन, तेजः तेजसि एव धारय इति वदन्ति ते। भवतः तेजः तेजसि एव धारय, रक्ष सर्वान् इमान् लोकान्, रक्षतु इति। पुनः अत्र आलोकं कर्तुमर्हसि इति वदति। क्षम्यतां, रक्ष रक्ष इति ते वदन्ति। देवतानां वचः श्रुत्वा सर्वलोकमहेश्वरः अङ्गीकरोति। बाढम् इति अब्रवीत्। सर्वान् पुनश्च इदम् उवाच, धारयिष्यामि अहं तेजः तेजसा एव सह उमया। उमया इत्युक्ते पार्वत्या सह तेजसा, तेजः धारयामि, धारयिष्यामि। हे त्रिदशाः, तेजः उत्पन्नं भवति यदा रतिक्रीडं भवति तदा। त्रिदशाः पृथिवी चैव निर्वाणम् अधिगच्छतु। इदानीं देवाः पृथ्वी अपि मिलित्वा प्रार्थनां कुर्वन्ति। इदानीं निर्वाणम् अधिगच्छतु इति वदन्ति, वदति भगवान् शङ्करः। निर्वाणम् अधिगच्छतु इत्युक्ते चिन्ता मा करोतु, शान्तिं प्राप्नोतु इति अर्थः। पूर्वं किम् आसीत्? ते सर्वे अपि किञ्चित् उद्विग्नमनाः इव ते आचरन्ति किल देवाः सर्वे। इदानीं शान्तचित्तेन भवन्तु भवन्तः सर्वे, भवतां सुखं भवतु इति शङ्करः निर्वाणं प्राप्नुवन्तु, अधिगच्छन्तु इत्युक्ते प्राप्नुवन्तु, निर्वाणम् अधिगच्छतु इति वदति। यदिदं क्षुभितं स्थानात् मम। इदानीं तेजः क्षुभितं भवति, उत्तमोत्तमं दिव्यं तेजं, दैवतेजं स्वस्थानात् मम इत्युक्ते शङ्करः वदति, मम शिवः शङ्करस्य क्षुभितं यत् तेजः भवति तत् कः, तत् मे मम तेजः कः धारयिष्यति इदानीम् इति वदति शङ्करः। इत्युक्ते मध्ये भवन्तः सर्वे निवारणं कुर्वन्ति, कः तत् तेजः धारयिष्यति ब्रुवन्तु इत्युक्ते वदन्तु, हे देवाः, हे सुरसत्तमाः इति शङ्करः वदति। तदानीं देवाः एवमुक्ताः ततो देवाः प्रत्यूचुः, प्रतिवदन्ति इत्युक्ते उत्तरं वदन्ति। वृषभध्वजः इत्युक्ते शङ्करः शिवः। यत् तेजः क्षुभितं हि अद्य तत् धरा धारयिष्यति इत्युक्ते भूमिः, धरा इत्युक्ते भूमिः, धारयिष्यति भूमि शक्नोति तत् इति वदति। एवमुक्तः सुरपतिः इत्युक्ते देवः, महादेवः शिवः शङ्करः प्रमुञ्चति महाबलः तेजसा पृथिवी, दिव्यतेजसा पृथिवी येन व्याप्ता। इदानीं यदा शिवः तत् तेजः तत्र
प्रमुञ्चति पृथिव्यां, तेन तेजसा पृथिवी व्याप्ता भवति। इत्युक्ते पर्वताः अपि, वृक्षाः अपि, वनानि अपि, सगिरिकानना सर्वमपि शिवस्य तेजसा सर्वं व्याप्ता भवति पृथिवी इति कथा। तावत्। ततः देवाः पुनः इदम् ऊचुः च अपि हुताशनम्। हुताशनः इत्युक्ते अग्निः। किं वदन्ति देवाः अग्निम्? आविशत्वं महातेजः रौद्रं वायुसमन्वितः इति वदन्ति। आविश इत्युक्ते प्रविशतु। कुत्र प्रविशतु? त्वम् अग्नि इत्युक्ते महातेजः। तत् रौद्रम् इत्युक्ते सामान्यं नास्ति, रुद्रस्य शङ्करस्य एव रौद्रं महातेजः भवान् प्रविशतु। वायुसमन्वितः, वायुना समन्वितः तत्र आविश। तत् अग्निना पुनः व्याप्तं सञ्जातम्। इदानीं किं करोति? अग्निना पुनर्व्याप्तं भवति किल तेजः। तत् तत् कथं भवति? सञ्जातं व्याप्तम् इत्युक्ते श्वेतपर्वतमिव भवति इति अस्ति तत् तेजः। दिव्यं शरवणं चैव पावकादित्यसन्निभं। पावक आदित्य समानं दिव्यं शरवणम् अपि भवति। तत् श्वेतवर्णयुक्त पर्वतमिव दिव्यम् इति अस्ति। यत्र जातः महातेजाः कार्तिकेयः, सः एव कार्तिकेयः यत्र जातः, उद्भवः इति अर्थः। कार्तिकेयस्य उद्भवः, सः कार्तिकेयः अग्निसम्भवः इति अस्ति। परन्तु तेजः तु शिवस्य तेजः किल, अतः एव शिवपुत्रः इति। अग्नि तु कारणम्। एवमस्ति कथा। अथ उमां च शिवं चैव देवाः सर्षिगणाः तथा पूजयामासुः अत्यर्थं सुप्रीतमनसः तदा इति। पूजय यथा ते देवाः। अथ शैलसुता उमा पार्वती हे राम त्रिदशान् इदम् अब्रवीत्। त्रिदशान् इत्युक्ते देवान्। देवाः तत्र आगच्छन्ति किल। देवान् किम् अब्रवीत् पार्वती देवी? स मन्युः इत्युक्ते अत्यन्तं क्रोधः प्रविशति पार्वत्यां। पार्वती सुमन्युः अशपत्, शापं करोति, शपति। सुमन्युः अशपत् सर्वान् क्रोधसंरक्तलोचना। तस्य नयनमपि क्रोधेन संरक्तः इत्युक्ते रक्तवर्णं भवति। सर्वान् देवान् मन्युना, सुमन्युः इत्युक्ते कोपेन, अशपत्। किम् अशपत्? यस्मात् कारणात् निवारिता च अहं संगता शिवेन मिलिता अहं पुत्रकाम्यया। पुत्र प्राप्तुम् इच्छया अहं शिवेन सह संगता। अहं निवारिता इत्युक्ते दूरीकृता। यस्मात् कारणात् निवारिता अहं, तस्मात् कारणात् अपत्यं स्वेषु दारेषु नोत्पादयितुम् अर्हता इति शापम्। इत्युक्ते देवानां स्वेषु दारेषु इत्युक्ते पत्नीषु, स्वेषु पत्नीषु पुत्रं न उत्पादयितुं शक्नुवन्ति इतः परम् इति शापं ददाति। इत्युक्ते इदानीं प्रजननं, देवानां मल्टिप्लिकेशन् इदानीं न भवति इति अर्थः अस्ति अत्र। तत् अत्यन्तं दारुणमस्ति शापं तत्। अपत्यं स्वेषु दारेषु
नोत्पादयितुमर्हता इति वदति। अद्य प्रभृति एतत् अस्माकं चलनचित्रेषु अपि भवति। अद्य प्रभृति इति कोपात् वदन्ति किल, आज से ये नहीं होगा, those kinds of dialogues. अद्य प्रभृति इत्युक्ते अद्य आरभ्य युष्माकम् अप्रजाः सन्तु पत्न्यः, पत्न्यः अपि अप्रजाः सन्तु इत्युक्ते प्रजननं न भवति, जननम् इत्यादिकं किमपि न भवति भवतां देवानां सुरलोके इति युष्माकम् अप्रजाः सन्तु पत्न्यः इति शापं ददाति। एवमुक्त्वा देवान् सर्वान् शशाप पृथिवीम् अपि, पृथिवीमपि शपति पार्वती देवी। एवमुक्त्वा सुरान् सर्वान् शशाप पृथिवीमपि। अवने इत्युक्ते हे भूमे, भूमिः अवनिः, हे अवने नैकरूपा त्वं बहुभार्या भविष्यसि इति शापं ददाति। इत्युक्ते हे भूमि, भवती एका एव रूपा न भवति, एकं शापं। पुनः बहुभार्या भविष्यति इत्युक्ते पतयः अपि बहवः पतयः भवन्ति इति शापम्। एका एव पतिः न भूम्याः इति शापं ददाति। अवनेनैकरूपा त्वं बहुभार्या भविष्यसि, न च पुत्रकृतां प्रीतिं मत्क्रोधकलुषीकृता प्राप्स्यसे त्वं सुदुर्मेधः मम पुत्रमनिच्छति। न च पुत्रकृतां प्रीतिं प्राप्स्यसे इति शापं ददाति। इत्युक्ते पुत्रं प्राप्नोमि इति सन्तोषं मम अस्ति वा इत्युक्ते न भवति भूम्याः इति शापं भवति। तादृशसन्तोषं न प्राप्नोति इति, तथा न प्राप्स्यसे इति भूमिं शापं ददाति। किमर्थं मत्क्रोधकलुषीकृता भवति, मत्क्रोधं कलुषीं कृतवती भवति, मत्क्रोधकलुषीं कृतवती भवति, अतः मत्क्रोधकलुषीकृता भवति। न पुत्रकृतां प्रीतिं प्राप्स्यसे त्वं। किमर्थम् इत्युक्ते सुदुर्मेधः, दुर्बुद्धिः भवत्याः, मम पुत्रम् अनिच्छति भवति इति तस्य पार्वत्याः शापमस्ति अत्र। तान् सर्वान् पीडितान् दृष्ट्वा, इदानीं ते सर्वे अपि दुःखं प्राप्नुवन्ति किल, सर्वे देवाः अपि पृथ्वी अपि। पीडितान् दृष्ट्वा सुरान्, तदा सुरपतिः इत्युक्ते शिवः तदा गमनाय उपचक्राम दिशं वरुणपालितं। वरुणपालितां दिशम् इत्युक्ते पश्चिमां दिशं गच्छति महादेवः शङ्करः उमया सहितः इति अर्थः। कथा स गत्वा तप आतिष्ठत् पार्श्वे तस्य उत्तरे गिरेः, तस्य उत्तरे पर्वत उत्तरदिशि पर्वतस्य पार्श्वे समीपे तप आतिष्ठत इत्युक्ते आचरति, आतिष्ठत् इत्युक्ते आचरति, तपः, तत्र गत्वा तपः करोति शङ्करः। हिमवत् प्रभावे शृङ्गे सह देव्या, सह देव्या इत्युक्ते पार्वत्या सह महेश्वरः। हिमवत् प्रभवे, हिमवत् पार्श्वे, प्रभवे शृङ्गे, तत्र हिमवतस्य शिखरं भवति किल, शिखरस्य तस्य पार्श्वे इति अर्थः। एष ते विस्तरः राम, विस्तरः राम शैलपुत्र्याः निवेदितः। इदानीं शैलपुत्र्याः विस्तरः उक्तः, निवेदितः मया। इदानीं गङ्गायाः प्रभावमपि शृणोतु। सः लक्ष्मणेन सह गङ्गायाः प्रभावं चैव शृणोतु।
सप्तत्रिंशः सर्गः। तप्यमाने तदा देवे सेन्द्राः साग्निपुरोगमाः। यदा तप्यमाने शिवे देवे शङ्करे इत्युक्ते यदा देवः तप्यते तदा सेन्द्राः साग्निपुरोगमाः, इन्द्रेण सह अग्निना सह देवाः सर्वे अपि इन्द्र अग्नि पुरतः ते भवन्ति, पृष्ठतः देवाः सर्वे अपि पितामहम् उपागमन्। ब्रह्म, पितामहः इत्युक्ते ब्रह्म, तस्य समीपे गच्छन्ति, उपगच्छन्ति। उपागमन् इत्युक्ते तत्र उपगच्छन्ति। किमर्थं? सेनापतिम् अभीप्सन्तः, सेनापतिम् इच्छन्ति, सेनापतिम् इच्छन्तः तत्र गच्छन्ति। ततो अब्रुवन् सुराः, ततः सुराः वदन्ति सर्वे भगवन्तं पितामहं, भगवन्तं पितामहं किं वदन्ति? प्रणिपत्य प्रणामं कृत्वा आदरेण सुराः, हे राम, सेन्द्राः साग्निपुरोगमाः, येन सेनापतिः देव, ते किं वदन्ति? येन सेनापतिः देव दत्तः भगवता पुरा। भगवता पुरा, भवता पुरा सेनापतिः दत्तः। इदानीं सः शङ्करः तपः परम् आस्ताय तप्यते सः स्म सहो मया। इदानीम् अस्माकं सेनापतिः देवः शङ्करः। वयं सर्वे प्रार्थितवन्तः इति विस्मृतवन्तः ते। इदानीं तपः परं तपः आस्ताय उमया सह तप्यते, तपः करोति लोककल्याणार्थम् इति, लोकहितार्थं करोति। यदत्र अन्तरं कार्यम्, इदानीं किम् अत्र कार्यम् अन्तरं यदस्ति तत् लोकानां हितकामेया वदतु किं कर्तव्यं? संविदत्स्व, विधानं करोतु। हे विधानज्ञ, विधानानां ज्ञानं केवलं ब्रह्मणः एव अस्ति किल। अतः त्वं हि नः परमा गतिः, वयं न जानीमः अन्यः मार्गः कः, त्वमेव शरणं, त्वमेव अस्माकं परमा गतिः इति वदति। नः इत्युक्ते अस्माकं। देवतानां वचः श्रुत्वा सर्वलोकपितामहः सान्त्वयति। हौ मधुरैः वाक्यैः, चिन्ता तदा मधुरैः वाक्यैः तेषां दुःखं भवति किञ्चित्, तदानीं सान्त्ववचनं करोति ब्रह्म। सान्त्वयन् मधुरैः वाक्यैः त्रिदशान् इदम् अब्रवीत्, देवान् इदम् अब्रवीत्। इदं वदति, किं वदति स्म? शैलपुत्र्या इत्युक्ते पार्वत्या यदुक्तं तन्न तत्, यत् तत् उक्तं किल, न प्रजाः स्वासु पत्नीषु इति यत् उक्तं किल, तस्याः तत् वचनम् अक्लिष्टं सत्यम् एव न संशयः। इत्युक्ते सामान्या नास्ति देवी पार्वती माता, यत् वचनं तस्याः वचनमस्ति तत् सुलभेन सत्यं भवति इति अर्थः। अत्र किमपि कष्टं न भवति सत्यं भवितुम्। अक्लिष्टं सत्यं तत् सामान्यवचनं न, तत् सत्यमेव भवति, तत्र संशयः एव नास्ति। तत् विरुद्धं कर्तुं ममापि शक्तिः नास्ति इति अर्थः अस्ति ब्रह्म। इयम् आकाशगङ्गा च। इदानीं पुत्रजननं कथं भवति? देवानां प्रजननं न भवति। इदानीं सेनापतिः आवश्यकं। किं कुर्मः इति तेषां प्रश्नः भवति। तदा तस्य शरणं ब्रह्म एव शरणं गतिः। एवं तदा ब्रह्म वदति, इयम् आकाशगङ्गा च यस्यां पुत्रं हुताशनः जनयिष्यति। गंगायां यदि अग्निः पुत्रं जनयिष्यति, देवानां सेनापतिम् अरिन्दमम्, देवानां सेनापति अरिन्दमम् अग्निः गंगायां कारयति।
तदा ज्येष्ठा शैलेन्द्रदुहिता गंगा अपि मानयिष्यति तं सुतं गंगा अपि सन्तोषेण अङ्गीकरोति। उमायाः अपि तद् बहुमतं भविष्यति न संशयः। उमायाः अपि तत् बहुमतम् इत्युक्ते तद् अभिप्रायमपि सम्यक् एव भवति, एवं कार्यं भवितुमर्हति इति ब्रह्मा वदति। तत् श्रुत्वा वचनं तस्य कृतार्थाः रघुनन्दन। इदानीं कार्यं कर्तुं शक्यते इति कृतार्थाः इत्युक्ते किञ्चित् सन्तुष्टाः इति अर्थः। रघुनन्दन प्रणिपत्य सुराः सर्वे पितामहम् अपूजयन्। ते गत्वा परमं राम कैलासं धातुमण्डितम् अग्निं नियोजयामासुः। अग्निं नियोजयन्ति ते सर्वे अपि। कैलासं गत्वा तत्र अग्निं नियोजयन्ति। पुत्रार्थं सर्वदेवताः देवकार्यम् इदं देव समादत्स्व हुताशन। हे अग्ने, हुताशन इत्युक्ते हे अग्ने, एतत् देवकार्यमिदं समादत्स्व पालयतु, कारयतु। शैल इत्युक्ते समाधानचित्तेन प्रापयतु कार्यं, स्थापयतु कार्यं, निर्वहतु इति अर्थः। समादत्स्व इत्युक्ते शैलपुत्र्यां महातेजः गंगायां तेज उत्सृज। गंगायां यदि पूर्वं तत् तेजः, शिवस्य तेजः आसीत्, तत् प्रविश्य श्वेतपर्वतमिव तत्सर्वम् आसीत् किल, तत् स्थापयतु। उत्सृज इत्युक्ते तत्र निक्षिपतु, स्थापयतु इति वदन्ति। शैलपुत्र्यां महातेजः गंगायां तेज उत्सृज, तेजः उत्सृज इति। देवतानां प्रतिज्ञाय गंगाम् अभ्येत्य पावकः, पावकः इत्युक्ते अग्निः, गंगाम् अभ्येत्य इत्युक्ते समीपं गत्वा, अभ्येत्य गंगायाः समीपं गत्वा देवानां प्रतिज्ञाय, प्रतिज्ञां कृत्वा गर्भं धारय वै देवी, हे देवी देवतानाम् इदं प्रियं। भवती गर्भं धारयति चेत्, तत् पुत्रजननं भवति चेत् देवतानाम् इदं प्रियं कार्यम् इति एतत् वचनं श्रुत्वा दिव्यं रूपम् अधारयत् अग्निः। स तस्याः महिमां दृष्ट्वा समन्तात् अवशीर्यत। व्याप्नोति, यथा यथा अग्निः व्याप्नोति तथा तथा गंगादेवी अपि व्याप्नोति। तथैव समन्ततः इत्युक्ते सर्वासु दिक्षु समन्ततः तदा देवीम् अभिषिञ्चत् पावकः। देवीं गंगाम् अभ्यषिञ्चत्। अभ्यषिञ्चत् इत्युक्ते तेन तेजः, तेजः भवति किल, तेन तेजसा अभिषिञ्चत पावकः। सर्वश्रोतांसि पूर्णानि इत्युक्ते अंगानि सर्वाणि गंगायाः पूर्णानि करोति पावकः। गंगायाः सर्वश्रोतांसि पूर्णानि गंगायाः रघुनंदन एवं अभ्यषिञ्चत, पूरयति इति कथा। तमुवाच, ततः तदनन्तरं तम् अग्निं गंगा किं वदति। गंगा उवाच, सर्वदेव पुरोगमं, सर्वाणां देवानां पुरतः गच्छति किल अग्निः। अस्माकमपि शब्दः आगच्छति चेत् अग्निकारणात् एव शब्दः अपि आगच्छति किल, अस्माकमपि तथैव। सर्वदेव पुरोगमं किं वदति गंगा। तमुवाच इत्युक्ते किम् उवाच। अशक्ता मम शक्तिः न अस्ति, अशक्ता धारणे धारयितुं देव, हे देव तेजः तव, तव तेजः
धारयितुं मम शक्तिः नास्ति, समुद्धृतं तेजः एतत् समुद्धृतमस्ति। उद्धृतम् इत्युक्ते अति तीव्रमस्ति। दह्यमाना अग्निना, अन्ते मम अन्ते अग्निना दह्यमाना तेजः वर्तते, तेन संप्रव्यथितचेतना अत्यन्तं दुःखम् अनुभवामि। प्रव्यथितचेतना, व्यथा व्यथा भवति, व्यथितं भवति चित्तं, मम अन्तरङ्गं भावं सर्वमपि अत्यन्तं पीडाम् अनुभवामि इति दह्यमाना, अग्निना अपि दह्यमाना अस्मि इति वदति। अशक्ता धारणे देव तेजस्तव समुद्धृतं, दह्यमाना अग्निना तेन संप्रव्यथितचेतना। अथ अब्रवीत् इदं गंगां सर्वदेवहुताशनः। अथ गंगाम् अग्निः सर्वदेवहुताशनः किं वदति? अब्रवीत्, इदम् अब्रवीत्। किम् इदम् अब्रवीत्? इह इत्युक्ते अत्र, हैमवते, हे गंगे, पार्श्वे पार्श्वे गर्भः, अयं गर्भः सन्निवेश्यताम्। अत्र सन्निवेश्यताम् इत्युक्ते अत्र प्रस्रवणं करोतु, इत्युक्ते अत्र प्रस्रावयतु, गर्भम् अत्र सन्निवेश्यताम् इति वदति। गर्भः, अयं गर्भः अत्र सन्निवेश्यतां। श्रुत्वा तु अग्निवचः गंगा तं गर्भम् अतिभास्वरम्। गर्भः कथं भवति इत्युक्ते अति कान्तियुक्तं भास्वरयुक्तं भवति। यथा सुवर्ण अग्निवर्णः भवति किल, सुवर्णवर्णम् अग्निवर्णं यथा भवति तादृशभास्वरं भवति। उत्ससर्ज इत्युक्ते उत्सृजति, तत्र प्रस्रावयति, श्रावयति, तत्र प्रस्रवणं भवति गर्भस्य। उत्ससर्ज महातेजाः श्रोतेभ्यः हि तदा अनघा। श्रोतेभ्यः इति तेभ्यः द्वारेण, श्रोतोभ्यः श्रोतद्वारेण गर्भं तत्र उत्सृजति गंगा तदा, यत् अस्याः निर्गतं तस्मात् तप्तजाम्बूनद प्रभम्। प्रभम् इत्युक्ते कान्तियुक्तं। कथं कान्तियुक्तम् इत्युक्ते तप्तजाम्बूनद इत्युक्ते सुवर्णं, जाम्बूनद इत्युक्ते सुवर्णं। यदा सुवर्णं तप्तं भवति तदा कथं भवति? जलरूपं, प्रवाहरूपं भवति किल, रसरूपं भवति किल, तदेव तप्तजाम्बूनदप्रभं काञ्चनं धरणीं प्राप्तं। सुवर्णं काञ्चनं यदा धरणीं प्राप्तं भवति, हिरण्यम् अतुलप्रभं भवति किल। हिरण्यम् इत्युक्ते सुवर्णमयम्, अतुलम् इत्युक्ते सामान्यकान्तिः नास्ति, तत् कान्तिः अत्यन्तं कान्तियुक्तं भवति। तत्रापि ताम्रमपि कार्ष्ण आयसं चैव तैक्ष्ण्यात् एव अभिजायत। न केवलं सुवर्णं, तत्र ताम्रमपि कार्ष्णम् इत्युक्ते कृष्णवर्णम्, आयसमपि इत्युक्ते बहु धातुयुक्तं, तत् मुख्यधातु, एतानि धातूनि। तैक्ष्ण्यात् एव अभिजायत, तीव्रं तैक्ष्ण्यं, तैक्ष्ण्यात् उद्भवन्ति तानि सर्वाणि, तानि वस्तूनि उद्भवन्ति तत्र।
किं तानि वस्तूनि हिरण्मयं ताम्रं कार्ष्णायस्तं तत्सर्वं तत्र अभिजायत। मलम् अपि तस्य अभवत् तत्र त्रपुसीसकम् एव च। तत् तस्मिन् स्थले मलरूपम् अपि कथम् अभवत् भूमौ? त्रपु सीसकम्। सीसकम् इत्युक्ते ग्लास् particles in the sand and all that. Tat sarvam api, everything was produced on the earth during that time. How earth got all these elements iti katha asti. Tat etat dharanim prapya nana dhatuhu avardhata. Tat etat dharanim prapya. Tadanantaram kim abhavat? Many elements have grown on the earth. Nana dhaturavardhata. Nikshipta matre garbhe tu tejo bihi abhiranjitam sarvam parvata sannadham sauvarnam abhavat vanam. Nikshipta matre tatra prasravayati kila nikshiptam nikshipati kila. निक्षिप्त मात्रे गर्भे तु तेजोभिः अभिरंजितं सर्वं पर्वत सन्नद्धं सौवर्णम् अभवत् वनं। वनं सर्वं कथम् अभवत्? कथम् अभिरंजितं, कथं सुंदर अलंकृतं, कथम् अभवत् तत् सर्वम् इत्युक्ते तेजोभिः सौवर्णम् अभवत् इति अर्थः। सौवर्णम् इत्युक्ते भवन्तः जानन्ति किल, सुवर्णयुक्त कान्तियुक्तं भवति सर्वमपि, पर्वतसन्नद्धमपि तथा पर्वतमपि तथा अभवत्, सर्वं वनमपि तथा अभवत्। एवं जातरूपम् इति ख्यातम्। ओ एतत् सर्वं कथं प्रसिद्धिम् अभवत्? एतत् सर्वं जातरूपम्, अत्र जननमपि अभवत् किल। तदर्थं सुवर्णस्य अग्निस्वरूपस्य अपि जातरूपम् इत्यपि एकं प्रसिद्धनाम अभवत्। ततः परं तदा आरभ्य एव तादृश पदम् आगतं लोके इति अर्थः। तदा प्रभृति राघव, तदा प्रभृति तादृशप्रसिद्धिः कथम् अभवत्? जातरूपम् इति प्रसिद्धिः कथम् अभवत्? सुवर्णं वा अग्निः वा इत्युक्ते एतदेव कारणम्। सुवर्णं पुरुषव्याघ्र हुताशन समप्रभम अग्निसमप्रभम तम कुमारं ततः जातं सेन्द्राः समरुद्गणाः। कुमारं जातं इंद्राः समरुद्गणाः क्षीरसंभावनार्थाय। तस्य क्षीर कथं क्षीरं सः पिबति इति चिन्तयित्वा कृत्तिकाः समयोजयन्, देवाः कृत्तिकाः तत्र समयोजयन्ति। ताः कृत्तिकाः क्षीरं जातमात्रस्य तस्य शिशोः जातमात्रस्य कृत्वा समयं कृत्वा इत्युक्ते अग्रीमेंट परस्परं ते चिन्तयन्ति कृत्तिकाः परस्परं। पुत्रः अस्माकं सर्वासाम्, अस्माकं सर्वासाम् अपि निश्चिताः उत्तमं समयं तथा ते कृतवन्तः कृत्तिकाः। किं ददुः? क्षीरं ददुः, क्षीरं ददति ताः कृत्तिकाः। तदनन्तरं ततस्तु देवताः सर्वा कार्तिकेयः इति अब्रुवन्। कृत्तिकानां क्षीरं पिबति इति कार्तिकेयः इति अब्रुवन्। पुत्रः त्रैलोक्यविख्यातः भविष्यति न संशयः। एषः त्रैलोक्यविख्यातः भविष्यति न संशयः। तेषां तद्वचनं श्रुत्वा स्कन्नं गर्भपरिस्रवे, गर्भपरिस्रवात् स्कन्नं भवति। स्कन्नम् इत्युक्ते स्खलनं, स्कन्नं भवति किल, तस्मात् गर्भः। अतः स्नापयन् परया लक्ष्म्या दीप्यमानं यथा अनलम्। अनलः इत्युक्ते अग्निः, दीप्यमानः अग्निः यथा भवति सः तथा भवति शिशुः।
स्नापयन् शुद्धिं स्नानं तत् कृत्वा परया लक्ष्म्या दीप्यमानः सः शिशुः स्कन्दः इति अब्रुवन् देवाः। किमर्थं स्कन्दः इति वदन्ति कार्तिकेयम् इत्युक्ते तत्र स्कन्नं परिस्रवे स्कन्नं, तदर्थं स्कन्दः इति वदन्ति। कार्तिकेयं महाबाहुं काकुत्स्थज्वलनोपनं, ज्वलन अग्निसमानम्, उपमम् इत्युक्ते समानं, प्रभं प्रादुर्भूतं ततः क्षीरं कृत्तिकानाम् उत्तमं। तदा क्षीरं उद्भवति, प्रादुर्भूतम् इत्युक्ते उद्भवति, कृत्तिकानाम् उत्तमोत्तमं क्षीरम् उद्भवति। षण्णां कति कृत्तिकाः सन्ति? षट् कृत्तिकाः सन्ति। षण्णां कृत्तिकानां षडाननो भूत्वा जग्राह स्तनजं पयः। पयः इत्युक्ते क्षीरं, स्तनात् उद्भवति किल क्षीरं, तदर्थं स्तनजं पयः षडाननो भूत्वा इत्युक्ते कार्तिकेयः एव षडाननः भूत्वा पिबति, जग्राह इत्युक्ते क्षीरं पिबति इति अर्थः। गृहीत्वा क्षीरम् एकान्ना सुकुमारवपुस्तदा अजयत् स्वेन वीर्येण दैत्यसैन्यगणान् विभुः। एकमेव दिनम्, एकान्ना इत्युक्ते एकमेव दिनं क्षीरं पीत्वा सुकुमारवपुः इत्युक्ते कथं भवति? एकं दिनं क्षीरं पिबति चेत् सुकुमारवपुः, शरीरं सुकुमारं भवति किल। तादृशसमये अपि एषः सेनापतिः युद्धं कृत्वा तस्य बलेन वीर्येण, सामान्यबलं नास्ति एतस्य इति, जयं प्राप्नोति। कान् मारयित्वा? दैत्यसैन्यगणान्। दैत्यसैन्यगणान् इत्युक्ते दैत्याः इत्युक्ते राक्षसाः इत्यादयः सर्वे दैत्याः इति ते वदन्ति किल। दैत्यसैन्यगणान् सर्वान् जयति विभुः इत्युक्ते सः, तस्य विभूतिः तथा अस्ति कार्तिकेयस्य इति। सुरसेना गणपतिम् अभ्यषिञ्चत् महाद्युतिं। सर्वे अपि देवसेना गणपतिं, देवसेना गणानां पतिं महाद्युतिं, ततः तम् अमराः इत्युक्ते देवाः सर्वे समेत्य अग्निपुरोगमाः, अग्निं पुरस्कृत्य तत्र आगच्छन्ति देवाः इति कथा अस्ति एतावत्पर्यन्तम्। एष ते राम गङ्गायाः विस्तरः अभिहितः मया कुमारसम्भवश्च एवम् एव धन्यः पुण्यः तथैव च। एतत् आख्यानं पुण्यः अस्ति, फलश्रुतिः अपि अस्ति एतस्य कथायाः श्रवणम्। एष ते राम गङ्गायाः विस्तरः अभिहितः मया। अभिहितः इत्युक्ते उक्तः मया, सम्पूर्णं विवरणं कृतः, विवरणं कृतम्, उक्तः, विस्तरः उक्तः इति अस्ति। मया कुमारसम्भवश्चैव धन्यः पुण्यः तथैव च। भक्तश्च यः कार्तिकेये, यः कार्तिकेयभक्तः भवति, हे राम भुवि मानवः, यः भक्तः मानवः कार्तिकेये भवति, सः भक्तः आयुष्मान् भवति, पुत्रपौत्रश्च भवति, पौत्रान् अपि प्राप्नोति, एवं पुत्रपौत्रान् सम्पत्तिः, स्कन्दसालोक्यतामपि व्रजेत्। उत्तमोत्तमलोकं, स्कन्द कार्तिकेयलोकमपि उत्तमोत्तमलोकमपि लोक्यतामपि प्राप्नोति इति 37 सर्गः समाप्तः। अग्रिमवर्गे वयं सगरस्य कथा आरभ्यते। तत्र एवं कार्तिकेयस्य कुमारसम्भवः, ततः तां कथां कौशिकः रामे निवेद्य
मधुराक्षरां कथां मधुराक्षराम् इति, मधुराक्षरां विश्वामित्रस्य वचनं तथा भवति। पुनरेव अपरं वाक्यं काकुत्स्थमिदम् अब्रवीत्, अयोध्याधिपतिः वीर पूर्वमासीत् नराधिपः सगरो नाम, सगरः इति नराधिपः, इक्ष्वाकूणां वंशः, वंशप्रभवः सगरः, धर्मात्मा प्रजाकामः स च अप्रजाः। तत्र वैदर्भ वैदर्भदुहिता राम केशिनी नाम नामतः। तो वैदर्भी केशिनी इति तस्य भार्या भवति, ज्येष्ठा सगरपत्नी। सा धर्मिष्ठा सत्यवादिनी। अरिष्टनेमेः दुहिता सुपर्णभगिनी तु सा द्वितीया। द्वितीया सुपर्णभगिनी इत्युक्ते वैनतेयस्य भगिनी द्वितीया पत्नी अस्ति। सुमतिः इति अस्ति द्वितीया पत्नी। सुकेशिनी सुमतिः इति कथा अग्रे वयं द्रक्ष्यामः। इदानीं मङ्गलश्लोकेन समापयामः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। हरि ओं, नमो नमः। धन्यवादः महोदय। धन्यवादः। विवरणम् अति सुन्दरम् आसीत्। धन्यवादः। नमस्ते। धन्यवादः महोदय। नमस्ते। नमस्ते महोदय। धन्यवादः।